रामो विरामो विरजो वेदांगो वेदवित्कविः उपेन्द्रो वामनः प्रांशुः कृष्णः काले मलापः विश्वनाथः प्रीतिदश्च सर्वदेव प्रियङ्करः वियद्व्यापी दारुरूपश्चन्द्रसूर्यविलोचनः गुप्तगङ्गोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः वेदो वेदविदव्यङ्गो राघवो मधुसूदनः सौम्यः सौम्यप्रदस्रष्टा शरणागतपालकः नीलाचलपतिः श्रीमानुपद्रवविनाशकृत् पतितपावनश्चक्री पतितोद्धारणप्रियः सरस्वती मूलाधारः श्रीवत्सः श्रीदयानिधिः प्रजापतिर्भृगुपतिर्भार्गवो नीलसुन्दरः योगमाया गुणरूपो जगति योनीश्वरो हरिः आदित्यः प्रलयोद्धारी आदौ संसारपालकः सहस्रबाहुः सर्वाङ्गः सहस्राक्षः सहस्रपात् सर्ववासी श्रियावासी तीर्थदेवो